नत्रेवाहं जातुनासं नत्वं त्वं जनादिपाः जनादिपाह न चैव न भविष्यामः सर्वे वयमतः परम् देहि नोऽस्मिन्यता देहे कौमारं यौवनं जरा तता देहान्तरप्राप्ति देरस्तत्र न मुह्यति मात्रा स्पशास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायिनो नित्याः ताप्तिक्षस्वभारता न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यशाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा अन्यानि संयाति नवानि देही नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्ति

तस्या यस्याम् जागृति भूतानि सारिशा पश्यतो मुने यत्नार्थान् कर्मणोन्यत्र लोकोऽयम् कर्म बन्दनः तदर्थम् कर्म कौन्तेय मुक्तसङ्गसमाचरः अन्नाद्भवन्ति भूतानि पर्जन्याधन्नसम्भवः यज्ञाद्भवति पर्जन्यो यज्ञः यद्यदाचरति श्रेष्ठः तत्तदेवेतरो स यत्प्रमाणम् कुरुते लोकस्तदनुवर्तते प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविम्